अत्यदृशशांगुलं पुरुषेगेतकं सर्वं विद्वतामस्तेषन्दुन्यतिरहति एतावादस्मदोऽध्यागपाधोऽस्य विश्वाभूतानि कृपादस्समदन्द्रपादोदरपुरुषः पाधोऽस्येहापवार्पधस्मास्मात्मराजजायिता विराजपुरुषस्याद्भुतपुरुषेण विशाः एव यज्ञपदं हता सुन्दस्यासिन्दाग्निष्मेतस्य रद्धविः पॉज बटन अत्यदृशांगुलं पुरुषे वेदकं सर्वं यद्भूततादश्रीशन्नेरत्रहति एतावादसब्दोद्धागतस्याद्भुतपुरुषेण विशाखात् देवाय यज्ञपदं वदावसन्दास्यः ग्रीष्मेऽद्न सप्तास्यात् देवाग्निद्वयं ब्राह्मणस्य समितिसुते अश्वेस्य पत्न्यौ नक्षत्रानुपमस्य व्याप्तुम् इष्टं मनिषाना अमं मनिषाना सर्वं मनिषाना तस्म्या रावणेमहे घातं यज्ञाय घातं यज्ञपतये दैवी स्वस्तिरस्सनः स्वस्तिर्वारुषेभ्यः वोद्धन्तिकार्भेषजम् सन्नो सिद्धपदे संचतुष्पदे पॉज बटन ఇంకా ఉన్న 15 అయిపోయింది ఓం యా ఫలహేర్యాఫలా పుష్పాయాస్య పుష్పణేః బృహస్పతి ప్రసూఖాస్తాహం మంచోత్సః శ్రీ సాయినాథ పంచామృతాభిషేకం నారికేళ ఫలోదస్నానం సమర్పయామి.